अभिवादये अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी सद्यः एव केनडा देशं प्राप्स्यति। कनानस्किस् नगरे आयोज्यमाने G7 इत्याख्यशिखरसम्मेलनस्य सम्पर्कसत्रे भागं गृह्णीयात् प्रधानमन्त्री। तत्र जागतिकशीर्षनेतृभिः सह तदीयानि द्विपक्षस्तरीयसमुपवेशनानि अपि भवेयुः। ईरानदेशेन पुनरपि विहितम् इस्रायेलदेशे अनारतं क्षेपण्यस्त्रपरं प्रहरणम्। इस्रायेलदेशस्य प्रधानमन्त्रिणा उक्तं खामेनेई इत्यस्य नाशात् परमेव सम्भवेत् शान्तिः। तावत् ट्रम्प इत्यसौ उक्तवान् तेहरान नागरिकाः एतत् क्षणमेव तेहरान नगरं त्यजन्तु इति। वित्तीय कार्यान्वयनपरेण कार्यदलेन पहलगाम आतङ्क्याक्रमणस्य दृढतया विहितं निन्दनम्। एतत् पक्षतः उक्तम् एतादृशानि आक्रमणानि न वित्तपोषणं विना सम्भवन्ति इति। बेंगलुरु क्रीडाङ्गणगत जनसम्भ्रमप्रकरणे अद्य भाजपादलीयानां भवेत् विरोधप्रदर्शनम्। भाजपादलीयाः नेतारः कार्यकर्तारः च मुख्यमन्त्रिणः सिद्धारमैया इत्येतस्य उपमुख्यमन्त्रिणः GK शिवकुमार इत्येतस्य च त्यागपत्राय कुर्युः विरोधप्रदर्शनम्। सौराष्ट्र कच्छ संभागयोः अनेकस्थानेषु प्रबलवृष्टिः सम्भाविता। गोवा कर्णाटक पश्चिमबङ्गालादिराज्येषु अपि वृष्टिः तत्र भवेत्। राष्ट्रियराजधानीक्षेत्रे तावत् शुक्रवासरं यावत् वृष्टेः सम्भावना। साम्प्रतं वार्ताः विस्तृतीकृताः। साइप्रस देशस्य स्वयात्रायाः अनन्तरं प्रधानमन्त्री केनडा देशे आयोक्ष्यमाणे G7 इत्येतस्मिन् शिखरसम्मेलने सम्मिलितः भविष्यति। कनानस्किस् इत्यत्र संयुक्तराज्य अमेरिका, ब्रिटेन, फ्रांस, जर्मनी, इटली, जापान, केनडा इत्येतान् सदस्यदेशान् समेत्य अनेक वैश्विकसंस्थाः अथ भारत, मेक्सिको, ऑस्ट्रेलिया इत्येते देशाः अपि सम्मिलिताः भविष्यन्ति। वस्तुतः कनानस्किस् नगरे आयोज्यमाने G7 इत्याख्यशिखरसम्मेलनस्य सम्पर्कसत्रे प्रधानमन्त्री भागं गृह्णीयात्, यत्र जागतिकशीर्षनेतृभिः सह तदीयानि द्विपक्षस्तरीयसमुपवेशनानि अपि भवेयुः। प्रधानमन्त्रिणः दिनद्वयात्मिकी साइप्रस देशस्य यात्रा उभयोः देशयोः मध्ये नवीनक्षेत्रगतसम्बन्धेभ्यः सफला सिद्धा। साइप्रस देशस्य यात्रायाः द्वितीये दिवसे प्रधानमन्त्रिणे नरेन्द्र मोदिने तत्रत्य सर्वोच्चसम्माननं दि ग्रैंड क्रॉस ऑफ द ऑर्डर ऑफ मकारियोस 3 इति विशिष्टं तत्र प्रदत्तं गतं। तस्मै सम्माननम् इदं साइप्रस देशस्य राष्ट्रपतिः निकोस क्रिस्टोडोलिडिस् इत्येषः प्रदत्तवान्। प्रधानमन्त्री नरेन्द्र मोदी सम्माननम् एतत् समस्तभारतीयेभ्यः समर्पितवान्। ध्येयास्पदमस्ति यत् प्रधानमन्त्रिणः एतद्धि 23तमं वैश्विकं सम्माननम् अस्ति। केन्द्रीय गृहमन्त्रालयः आगामि जनगणनाम् आलक्ष्य अधिसूचनां सम्बद्धां प्रकाशितवान्। जनगणना 27-2000तमे वर्षे चरणद्वये सम्पन्ना भविष्यति। केन्द्रशासितप्रदेशयोः लद्दाख जम्मूकश्मीरयोः अथ हिमाचलप्रदेशोत्तराखण्डराज्ययोः हिमाप्लावितक्षेत्रेषु 26-2000तमवर्षस्य अक्टोबर् मासस्य प्रथमदिनाङ्कं यावत् जनगणना सम्पन्ना भविष्यति। इतः पूर्वं केन्द्रीय गृहसहकारिता मन्त्री अमित शाहः उच्चस्तरीयोपवेशने आगामि जनगणना सम्बद्धां सज्जतां समीक्षितवान्। ध्यातव्यमस्ति यत् जनगणनायाः प्रथमे चरणे भवनानां सूचीकरणानुगुणं गणना अथ एकैकपरिवारस्य आवासीयस्थितिपरा सूचना च एकत्रिता भविष्यति। तदनु द्वितीये चरणे प्रत्येकस्मिन् गृहे निवसतां जनानां संख्या, सामाजिकार्थिक सांस्कृतिक सम्बद्धाः सूचनाः सङ्ग्रहीष्यन्ते। जनगणनायाम् एतस्यां जातिगणना अपि अन्तर्भूता स्यात्। जनगणनेतिहासानुसारेण एषा षोडशी जनगणना स्यात्, परं स्वतन्त्रता समर्जनात् पश्चात् तु एषा
अष्टमी जनगणना भवेत्। अन्ताराष्ट्रीय योग दिवसमालक्ष्य राजस्थान विधानसभायां सामूहिक योग कार्यक्रमः आयोजितः। राजस्थान विधानसभाध्यक्षः वासुदेव देवनानी इत्येषः योगाधृते एतस्मिन् कार्यक्रमे सम्मिलितः अभवत्। इण्डियन् योग एसोसिएशन् क्रीडा भारती इत्येतयोः संस्थयोः संयुक्तोपक्रमे आयोजिते कार्यक्रमे तेन सह विधायकाः, विधानसभाधिकारिणः, कर्मचारिणः च योगासनाभ्यासं सम्पादितवन्तः। विश्व योग दिवस के 11वें के अवसर पर हमने पूर्व तैयारी की दृष्टि से आज विधानसभा के साथी गणों के साथ, जिसमें मंत्री और विधायक गण भी थे और विधानसभा के भी सारे सदस्य थे, उनके साथ योग करने का जो सौभाग्य प्राप्त हुआ। मैं समझता हूँ योग हमारे शरीर के लिए, मन के लिए, बुद्धि के लिए, आत्मा के लिए बहुत आवश्यक है। क्यों? सारे शरीर जब तक स्ट्रेचिंग नहीं होगा, उसका व्यायाम नहीं होगा, तब तक हमारा मन भी चंचल होता हुआ भटकता रहता है। और आज इस शरीर के लिए स्वस्थ रहना जो आवश्यक है, तो ईश्वर ने हमको ये शरीर दिया है, इसको संभाल के रखना भी हमारा काम है। मैं धन्यवाद दूंगा, आभार व्यक्त करूंगा हमारे माननीय प्रधानमंत्री जी का और बाबा रामदेव का। केन्द्र प्रशासनस्य 11 वर्षाणाम् अथ दिल्ली प्रशासनस्य शतदिनानां सम्पूर्त्यवसरे दिल्लीस्थिते भाजपेति दलीय कार्यालये प्रदर्शनीपरः कार्यक्रमः आयोजितः। केन्द्रीयमन्त्री हरदीप सिंह पुरी इत्यसौ एतस्याः प्रदर्शन्याः उद्घाटनं विहितवान्। असौ दिल्ल्यां जातानि विकासकार्याणि आधृत्य दिल्ल्याः मुख्यमन्त्रिपदासीनायाः रेखा गुप्ता इत्येतस्याः कार्यं भृशं प्रशंसितवान्। ईरान देशेन इस्राएल देशे पुनरपि अनारतं क्षेपण्यस्त्रपरं प्रहरणं विहितमस्ति। इस्राएल देशस्य प्रधानमन्त्रिणा एतन्मध्ये उक्तं यत् खामेनेई इत्यस्य नाशात् परमेव तावत् शान्तिः सम्भवेत्। अपरत्र ट्रम्प इत्यसौ तेहरान नागरिकान् परामृष्टवान् यत् एतत् क्षणमेव ते तेहरान नगरं त्यजन्तु इति। तावद् ईरान देशस्य रिवोल्यूशनरी गार्ड्स इत्येतस्य पूर्वप्रमुखः मोहसेन रेजाई इत्यसौ कथितवान् यत् ईरान देशः परमाणुविस्फोटकनिर्माणस्य प्रयत्नं न कृतवान् अथा नैव करिष्यति अपि। राष्ट्रियवाहिन्यां तत्रत्याम् एकस्यां रेजाई इत्यसौ इस्राएलदेशेन कृतस्य आक्रमणस्य दिनद्वयानन्तरम् तत्र उक्तवान्। असौ अग्रे अवदत् यत् इस्राएलदेशः यदि स्वसहयोगिभिः सह अग्रे याति तर्हि तस्य देशः अपि एतदर्थं सर्वथा तत्परः इति। वित्तीय कार्यान्वयनपरेण कार्यदलेन पहलगामातङ्क्याक्रमणस्य दृढतया निन्दनं विहितमस्ति। तावत् एतत्पक्षतः एतदुक्तं यत् एतादृशानि आक्रमणानि न वस्तुतः वित्तपोषणं विना सम्भवन्ति इति अवधेयास्पदम्। नवदिल्ल्याः भारतीय राष्ट्रीय विज्ञानाकादम्याः सभागारे ह्यः भारतीय दार्शनिकानुसन्धान परिषदः नूतन प्रतीकचिह्नस्य अनावरणं जातम्। केन्द्रीय शिक्षामन्त्रिणः धर्मेन्द्र प्रधानस्य समुपस्थित्याम् ICPR इत्येवं प्रसिद्धायाः परिषदः प्रतीकचिह्ने सत्यधर्माय दृष्टये इत्येतत् उपनिषदवचनं ध्येयवाक्यांशत्वेन प्रस्तुतम् अभवत्। भारतीय दार्शनिकानुसन्धान परिषदा पुरस्कार वितरण पुरस्कार विमोचन समारोहाख्ये विशिष्टे कार्यक्रमे तावत् भारतीय दर्शन राष्ट्रियतादि विषयाधृतानां 7 पुस्तकानां विमोचनम् अपि जातम्। विकसित भारते दर्शनस्य भूमिका, राष्ट्रियैकतायां दर्शनम् इत्येतद् विषयद्वयम् आश्रित्योः राष्ट्रस्तरीय निबन्धलेखन प्रतियोगितयोः विजेतारः अपि अत्र शिक्षामन्त्र्यादिभिः सान्निध्ये पुरस्कृताः। एते विजेतारः विद्यावारिधि परास्नातक स्नातकस्तरेषु विभक्ताः आसन्। तावदेतस्मिन् विशिष्टे समारोहे दर्शनोपयोगिता विषयम् अभिलक्ष्य शिक्षामन्त्री धर्मेन्द्र प्रधानः स्वविचारम् अभिव्यक्तवान्। कोई भी सभ्यता बिना हेतु के, बिना रीजनिंग के, बिना लॉजिक के, इसको थोड़ा और गहराई से समझे तो बिना दर्शन के चल ही नहीं सकता है। भारत अनादि काल से एक सभ्यता के नाते आज तक पहुंचा है। मैं तो रामायण महाभारत बहुत लोगों ने इसको इंटरप्रेट किया है, बहुत ढंग से इंटरप्रेट किया है। आज भी भारतीय दर्शनों को
आज के आधार पे, आज की समय की कसौटी पे भविष्य मार्ग के लिए आप लोग ऐसे ही प्रभावशाली ढंग से काम करते रहोगे। ICPR उस काम को आगे बढ़ाते रहेगा। भारतीय दार्शनिकानुसंधान परिषदा समायोजिते पुरस्कार वितरण पुस्तक विमोचन समारोहाख्ये विशिष्टे कार्यक्रमे आङ्ग्लशोधपत्रिकायाः पश्चात् संस्कृत हिंदी भाषान्वितायाः षाण्मासिक्याः दर्शन इत्याख्यायाः शोधपत्रिकायाः अपि विमोचनं जातम्। भारतीय दार्शनिकानुसंधान परिषदः सदस्य सचिवः प्रोफेसर सच्चिदानंद मिश्रः संस्कृतम् एतस्मिन् विषये संसूचितवान्। भारतीय दार्शनिक अनुसंधान परिषदा दर्शनम् इति नाम्ना एका पत्रिका इदानीं प्रारब्धा। द्विभाषीया पत्रिका, संस्कृत भाषामाध्यमेन हिंदी भाषामाध्यमेन च अत्र आलेखाः सङ्कलिताः भवन्ति। तर्हि प्रथमः अङ्कः प्रवेशाङ्कः इदानीं प्रकाशं गतः। अग्रिमः अङ्कोऽपि शीघ्रमेव प्रकाशमिष्यति। तत्र अनेके आलेखाः आगताः सन्ति, आगच्छन्ति च, परन्तु सर्वेपि आलेखाः अस्माभिः नैव प्रकाश्यन्ते। तत्र विविच्य ये उत्तमाः आलेखाः भवन्ति ते एव आलेखाः अत्र प्रकाश्यन्ते। भारतीय दार्शनिक अनुसंधान परिषदा यदि काचन पत्रिका एवं प्रकाश्यते तर्हि तस्याः पत्रिकायाः तेषाम् आलेखानां महत्त्वं न्यूनं भविष्यति। एतदेव विचार्य संस्कृतभाषामाध्यमेन हिन्दीभाषामाध्यमेन च एषा पत्रिका प्रारब्धा। वस्तुतः आङ्ग्लभाषामाध्यमेन प्रथममेव एका पत्रिका प्रकाशिता भवति, JICPR, जर्नल ऑफ इंडियन काउंसिल ऑफ फिलोसॉफिकल रिसर्च। परन्तु हिन्दीभाषामाध्यमेन इदानीं संस्कृतभाषामाध्यमेन च एषा पत्रिका इदानीं प्रारब्धा भवति। प्रोफेसर सच्चिदानंद मिश्रः पुस्तक विमोचनक्रमे स्वपुस्तकस्य अपि वैशिष्ट्यं पुस्तकप्रणयनावध्यादिविषयेण सह प्रतिपादितवान्। बिभ्रम विवेक नाम्ना एका ग्रन्थः लिखितः विद्यते मण्डनमिश्रेण। मण्डनमिश्रः वस्तुतः इदं प्रथमतया भ्रमविषयकं विषयम् आधारीकृत्य कञ्चन स्वतन्त्रं ग्रन्थं लिखितवान्। तस्य ग्रन्थस्य जर्मन भाषामाध्यमेन एका व्याख्या बहुकालात् प्रागेव प्रकाशिता, परन्तु संस्कृतभाषामाध्यमेन काचन व्याख्या नासीत्, हिन्दीभाषामाध्यमेनापि काचन व्याख्या नासीत्। अत एव मया चिन्तितं यत् संस्कृतभाषामाध्यमेन एका व्याख्या भवेत्। यतोहि ग्रन्थः अत्यन्तं विलक्षणः विद्यते, गभीरः विद्यते। अत एव दौष्कस्यैवास्ति मे गतिः इति मया तत्र लिखितमस्ति। तावत् भारतीय दार्शनिकानुसंधान परिषदा पुरस्कार वितरण पुस्तक विमोचन समारोहाख्ये विशिष्टे कार्यक्रमे भारतीय दर्शन राष्ट्रीयतादि विषयाधृतानां 7 पुस्तकानां विमोचनमपि जातं, यत्र वेदान्ताधृतस्य पुस्तकविशेषस्य विमोचनं तत्र विशिष्टं। युगानुरूपम् आङ्ग्लभाषायां लिखितस्य एतस्य पुस्तकस्य वैशिष्ट्यविषयं संस्कृतेन ज्ञापितवान् लेखकः स्वयम् आचार्य श्रीनिवासमूर्तिः। भारतीय तत्वशास्त्रे विशेषः इति कश्चन अमूर्तः पदार्थः, तस्य आवश्यकता का अस्ति इति मध्वाचार्याणां ग्रन्थेषु वैपुल्येन विवरणमस्ति। विशेषः इति तत्त्वं तस्य अनुसन्धाने सर्वेषां प्रश्नानां समाधानकरम् उत्तरं लभ्यते। अयञ्च विषयः सर्वैः ज्ञातव्यः इति मनसि निधाय गुरूणां विश्वेशतीर्थशिष्यपादानाम् अनुग्रहेण प्रेरितः इदं पुस्तकम् आङ्ग्लभाषायां रचितवान्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।